नुकम् विष्णोर्विष्णोर्नुकम् वीर्याणि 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 नुकम् वीर्याणि प्रप्रवीर्याणि नुकम् वीर्याणि वीर्याणि प्रप्रवीर्याणि वीर्याणि प्रवोचम् वोचम् प्रवीर्याणि वीर्याणि प्रवोचम् वोचम् प्रप्रवोचम् यो वोचम् प्रप्रवोचम् यः यो वोचम् वोचम् यः पार्थिवानि पार्थिवानि यो वोचम् वोचम् यः पार्थिवानि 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 यो यः पार्थिवानि विभमे विभमे पार्थिवानि यो यः पार्थिवानि विभमे पार्थिवानि विभमे विभमे पार्थिवानि पार्थिवानि विभमे रजागुंसि रजागुंसि विभमे पार्थिवानि पार्थिवानि विभमे रजागुंसि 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 विभमे विभमे रजागुंसि यो रजागुंसि विभमे विभमे रजागुंसि यः मम इति विममे रजागुंसि यो रजागुंसि रजागुंसि यो अस्कभायदस्कभायद्यो रजागुंसि रजागुंसि यो अस्कभायत् यो अस्कभायदस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायद्यो यो अस्कभायदुत्तरमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थगो सधस्थमुत्तरमस्कभायदस्कभायदुत्तरगो सधस्थम् उत्तरगुं सधस्तगुं सधस्थमुत्तरमुत्तरगुं सधस्थम् विचक्रमाणो विचक्रमाणः सधस्थमुत्तरमुत्तरगुं सधस्थम् विचक्रमाणः सधस्थम् विचक्रमाणो विचक्रमाणः सधस्थगुं सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणः सधस्थगुं सधस्थम् विचक्रमाणस्त्रेधा सधस्थमिति सधस्थम् विचक्रमाणस्त्रेधा त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगाय उरुगायस्त्रेधा विचक्रमाणो विचक्रमाणस्त्रेधोरुगायः विचक्रमाण इति विचक्रमाणः त्रेधोरुगाय उरुगायस्त्रेधा त्रेधोरुगायो विष्णोर्विष्णोरुगायस्त्रेधा त्रेधोरुगायो विष्णो